91st दशकं श्रीकृष्णत्वत्पदोपासनम् अभयतमं बद्धमित्यार्थदृष्टेः मर्त्यस्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतानिह भजनविधीन् आस्थितो मोहमार्गे धावन्नपि अवृताक्षः स्खलति न कुहचत् देवाखिलात्मा भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वयि सौ अर्पयामि ज्यात्यापेह श्वपाकः त्वयि निहितमनः कर्म वागीन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदात् विप्रवर्यः भीतिर्नाम द्वितीयात् भवति ननु मनः कल्पितं च द्वितीयम् तेन ऐक्य अभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्या माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तत्त्वां भक्त्या महत्या सततम् अनुभजन् ईशभीतिं विजह्या भक्तेः उत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयात् मम खलु सततं तन्मुखात् उन्मिषद्भिः त्वत्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु अधिकबहुमतिः जन्मकर्माणि भूयो गायन् क्षेमाणि नामानि अपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यद्धासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगाय उन्मादेव प्रनृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम् भूतानि एतानि भूतात्मकम् अपि सकलं पक्षि मत्स्यान्मृगादीन् मत्यान्मित्राणि शत्रूनपि यमितमतिः त्वत्मयानि आनमानि त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्य अवबोधः अपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुदृढाद्यैः तव सरणिभवैः त्वत्निलीन आशयत्वात् चिन्ता सातत्यशाली निमिषलवम् अपि त्वत्पदात् अप्रकम्पः इष्टानिष्टेषु तुष्टि व्यसनविरहितो माहिकत्व अवबोधात् ज्योत्स्नाभिः त्वत्नख इन्दोः अधिक शिशिरितेन आत्मना सञ्चरेयम् भूतेषु येषु त्वत् ऐक्यस्मृति समधिगतौ नाधिकारो अधुना चेत् त्वत्
प्रेम त्वत्क मैत्री जटमतिषु कृपा द्वत्सु भूयात् उपेक्षा अर्चायां वासमर्चा कुतुकमुरतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतम् उपलभते भक्तलोक उत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुत् आदि आत्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मवलिविवश गतीन् दुःखजाले क्षिपन्ति त्वन्माया माम् अभिभून्मा माम् अयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिः एवम् इति अवदत् अयि विभो सिद्धयोगी प्रबुद्धः दुःखानि आलोक्य जन्तुषु अलम् उदितविवेको अहम् आचार्यवर्यात् लब्ध्वा त्वत्रूपतत्त्वं गुणचरितकथान् उद्भवत् भक्तिभूमा मायां येनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्या अयं पूर्वरङ्गः पवनपुरपदे नाशय अशेषरोगान् 92nd दशकं वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानि इति बुद्ध्वा तानि त्वयि अर्पितानि एव हि तमनुचरन् यानि नैष्कर्म्यैष मा भूत् वेदैः निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जं चेत् अवाप्तं तदपि खलु भवत् अर्पये चित्प्रकाशे यः तु अन्यः कर्मयोग तव भजनमयः तत्र च अभीष्टमूर्तिं हृद्यां सत्त्व एकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैः गन्धैः निवेद्यैः अपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधत् अपि विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्राः त्वत्कथाधिश्रवणविरहिता आसतं ते दयार्हाः त्वत्पाद आसन्न यातान् द्विजकुलजनुषो हन्त शोचामि अशान्तान् नृत्यर्थं ते यजन्तो बहुकथितम् अपि त्वाम् अनाकर्णयन्तो तृप्ता विद्या अभिजात्यैः किमु न विदधते तादृशं मा कृता माम् पापो अयं कृष्ण राम इति अभिलभति निजं गूहितं दुश्चरित्रं निर्लज्जस्य अस्य वाचा बहुतर कथनीयानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णु इत्थं मुदान्ते निन्दन्ति उच्चैः हसन्ति त्वयि निहितमदीन् तादृशं मा कृता माम् श्वेतच्छायां कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां श्रुव आदि अङ्गितम् अरुणदनं यज्ञरूपं
यजन्ते सेवन्ते तन्त्रमार्गैः विलसत् अरिगतं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैः इह कलिसमये मानुषास्त्वं भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैः एव मार्गैः अखिलत्न चिरात् त्वत्प्रसादं भजन्ते जाताः त्रेताकृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविषरसैः मा विभो वञ्चयास्मिन् भक्ताः तावत् कलौ स्युः द्रमिलभुवि ततौ भूरिशः तत्र च उच्चैः कावेरी ताम्रपर्णे अनुकिलकृतमालां च पुण्यां प्रतीचीं हामाम् अपि एतदन्तर्भवम् अपि च विभो किञ्चित् अंशत् रसं त्वये आशापाशैः निबध्य भ्रमय न भगवन् पूरय त्वत्निषेवाम् दृष्ट्वा धर्मद्रुहं तं कलिम् अपकरणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्टखड्गो अपि न विनहितवान् सारवेदी गुणांशात् त्वत्सेवाद्या आशु सिद्ध्येत् असत् इह न तथा त्वत्परे च एष भीरुः यत्तु प्रागेव रोगादिभिः अपहरते तत्र हा शिक्षय येनं गङ्गा गीता च गायत्री अपि च तुलसिका गोपिका चन्दनं तत् साळग्राम अभिपूजा परपुरुष तथा एकादशी नामवर्णाः एतानि अष्टा अपि आयत्नान्यै कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदाने इति अभिदधुः ऋषयः तेषु मां सञ्जयेथाः देवर्षीणां पितॄणाम् अपि न पुनः ऋणी किङ्करो वा स भूम यो असौ सर्वात्मना त्वां शरणम् अमु उपगतः सर्वकृत्यानि हित्वा तस्य उत्पन्नं विकर्मा अपि अखिलम् अपनुदसि एव चित्तस्थितस्त्वं तन्मे पापवुत्थतापान् पवनपुरपते वृन्दिभक्तिं प्रणीयाः